ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याम् अष्टमः पाठः। अष्टमः अकारान्तः पुल्लिङ्गः अष्टमशब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनम्। अष्टमः विशेषणं पाठः विशेष्यः। अष्टानां पूरणः अष्टमः। आठवां पाठ एनिमिदव पाठमु। आश्रमस्थाः जनाः। आश्रमस्थाः अकारान्तः पुल्लिङ्गः आश्रमस्थशब्दः प्रथमा विभक्तिः बहुवचनं। जनाः अकारान्तः पुल्लिङ्गः जनशब्दः प्रथमा विभक्तिः बहुवचनम्। आश्रमस्थाः विशेषणं जनाः विशेष्यः। आसमन्तात् श्राम्यन्ते अत्र इति आश्रमः। आश्रमे तिष्ठति इति आश्रमस्थः ते आश्रमस्थाः। आश्रम में रहने वाले लोग आश्रमंलो उंडे जनुलु। अहो पुण्यम अस्य ऋषेः दर्शनम्। अहो अव्ययः पुण्यम अकारान्तः नपुंसकलिङ्ग पुण्यशब्दः प्रथमा विभक्तिः एकवचनम्। अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं। ऋषेः इकारान्तः पुल्लिङ्गः ऋषिशब्दः षष्ठी विभक्तिः एकवचनं। दर्शनम् अकारान्तः नपुंसकलिङ्ग दर्शनशब्दः प्रथमा विभक्तिः एकवचनं। पुण्यं विशेषणं दर्शनं विशेष्यः। अस्य विशेषणं ऋषेः विशेष्यः। ऋषति प्राप्नोति सर्वान् मंत्रान् ज्ञानेन पश्यति संसारपारं वा इति ऋषिः। तस्य ऋषेः। ओहो इस ऋषि का दर्शन पुण्य है। ओहो ई ऋषियों का दर्शनमु पुण्यमु। अस्य आश्रमस्य अयम् अधिपतिः। अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनम्। आश्रमस्य अकारान्तः पुल्लिङ्गः आश्रमशब्दः षष्ठी विभक्तिः एकवचनम्। अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनम्। अधिपतिः इकारान्तः पुल्लिङ्गः अधिपतिशब्दः प्रथमा विभक्तिः एकवचनम्। अस्य विशेषणम् आश्रमस्य विशेष्यः। अयं विशेषणम् अधिपतिः विशेष्यः। इस आश्रम का यह स्वामी। इतडु ई आश्रमानिकी स्वामी। शुद्धम अस्य आचरणं प्रशांता च मूर्तिः। शुद्धम अकारान्तः नपुंसकलिङ्ग शुद्धशब्दः प्रथमा विभक्तिः एकवचनम्। अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनम्। आचरणम् अकारान्तः नपुंसकलिङ्ग आचरणशब्दः प्रथमा विभक्तिः एकवचनं। प्रशांता आकारान्तः स्त्रीलिङ्गः प्रशांता शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। मूर्तिः इकारान्तः स्त्रीलिङ्गः मूर्तिशब्दः प्रथमा विभक्तिः एकवचनं। शुद्धं विशेषणम् आचरणं विशेष्यः। प्रशांता विशेषणं मूर्तिः विशेष्यः। इसका आचरण शुद्ध और स्वरूप प्रशांत है। इतनी आचरणము శుద్ధము మరియు స్వరూపము ప్రశాంతమైనది। విద్యాయాः నిధిः एव अयं वर्तते। विद्यायाः आकारान्तः स्त्रीलिङ्गः विद्याशब्दः षष्ठी विभक्तिः एकवचनं। निधिः इकारान्तः पुल्लिङ्गः निधिशब्दः प्रथमा विभक्तिः एकवचनम्। एव अव्ययः अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं। वर्तते वृतुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनम्। निधीयते अत्र इति निधिः। यह विद्या का खजाना ही है। इतडु विद्ययोक्क निधिये। संतोषः एव अस्य परं धनं। संतोषः अकारान्तः पुल्लिङ्गः सन्तोषशब्दः प्रथमा विभक्तिः एकवचनम्। एव अव्ययः अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं। परम् अकारान्तः नपुंसकलिङ्ग परशब्दः प्रथमा विभक्तिः एकवचनं। धनम् अकारान्तः नपुंसकलिङ्ग धनशब्दः प्रथमा विभक्तिः एकवचनं। परम विशेषणं धनम विशेष्यः। संतोष ही इसका परम धन है। संतोष में इतनी परम धनमु। ईशभक्तेः अनुष्ठानम् एव अस्य उद्योगः। ईशभक्तेः इकारान्तः स्त्रीलिङ्गः ईशभक्तिशब्दः
षष्ठी विभक्तिः एकवचनम् अनुष्ठानम् अकारान्तः नपुंसकलिङ्ग अनुष्ठानशब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः अस्य सर्वनामपुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनम् उद्योगः अकारान्तः पुल्लिङ्गः उद्योगशब्दः प्रथमा विभक्तिः एकवचनम् ईष्टे इति ईशः भज्यते इति भक्तिः ईशस्य भक्तिः ईशभक्तिः तस्य ईशभक्तेः ईश भक्ति का अनुष्ठान ही इसका परिश्रम है। ईश भक्ति अनुष्ठान में इतनी श्रम एषः ऋषिः एतस्मिन् आश्रमे वसति एषः सर्वनाम पुल्लिंग इदम् एतत् शब्दः प्रथमा विभक्तिः एकवचनं ऋषिः इकारान्तः पुल्लिङ्गः ऋषिशब्दः प्रथमा विभक्तिः एकवचनम् एतस्मिन् सर्वनाम पुल्लिङ्ग एतत् शब्दः सप्तमी विभक्तिः एकवचनम् आश्रमे अकारान्तः पुल्लिङ्गः आश्रमशब्दः सप्तमी विभक्तिः एकवचनं वसति वसनिवास्य धातुः लट् लकार प्रथमपुरुषः एकवचनम् एषः विशेषणं ऋषिः विशेष्यः एतस्मिन् विशेषणम् आश्रमे विशेष्यः। यह ऋषि इस आश्रम में रहता है। ఈ ఋషి ఈ ఆశ్రమంలో నివసించుచున్నాడు। తేన సర్వం ఏతత్ స్థలం పవిత్రం భవతి। తేన సర్వనామ నపుంసకలింగ తత్ శబ్దः తృతీయా విభక్తిः ఏకవచనం సర్వం सर्वनाम नपुंसकलिंग सर्वशब्दः प्रथमा विभक्तिः एकवचनम् एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं स्थलम् अकारान्तः नपुंसकलिंग स्थलशब्दः प्रथमा विभक्तिः एकवचनं पवित्रम् अकारान्तः नपुंसकलिंग पवित्रशब्दः प्रथमा विभक्तिः एकवचनं भवति भूसत्तायां धातुः लट् लकार प्रथमपुरुषः एकवचनं सर्वम् एतत् पवित्रं विशेषणानि स्थलं विशेष्यः पूयते अनेन इति पवित्रम् उससे सारा यह स्थल पवित्र होता है। दानिचे इदंतस्थलमु पवित्रमैतुन्नदि अयं मुनिः शिष्यान् वेदान् अध्यापयति। अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं मुनिः इकारान्तः पुल्लिंगः मुनिशब्दः प्रथमा विभक्तिः एकवचनं शिष्यान् अकारान्तः पुल्लिंगः शिष्यशब्दः द्वितीया विभक्तिः बहुवचनं वेदान् अकारान्तः पुल्लिंगः वेदशब्दः द्वितीया विभक्तिः बहुवचनं अध्यापयति अध्यापि धातुः लट् लकार प्रथमपुरुषः एकवचनम् अयं विशेषणं मुनिः विशेष्यः। यह मुनि शिष्यों को वेद पढ़ाता है। ఈ ముని శిష్యులకు వేదాలను చదివిపిస్తున్నాడు। సర్వాచ సా వేద విద్య అస్య జిహ్వాగ్రే వర్తతే। सर्वा सर्वनाम स्त्रीलिंग सर्वशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः सा सर्वनाम स्त्रीलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं वेदविद्या आकारान्तः स्त्रीलिंगः वेदविद्या शब्दः प्रथमा विभक्तिः एकवचनं अस्य सर्वनाम पुल्लिंग इदं शब्दः षष्ठी विभक्तिः एकवचनं जिह्वाग्रे अकारान्तः नपुंसकलिंग जिह्वाग्र शब्दः सप्तमी विभक्तिः एकवचनं वर्तते वृतुवर्तने धातुः लट् लकार प्रथमपुरुषः एकवचनं सर्वा सा विशेषणे वेदविद्या विशेष्यः। वेदस्य विद्या वेदविद्या जिह्वायाः जयति रसम् अनया इति जिह्वा जिह्वायाः अग्रं जिह्वाग्रं तस्मिन् जिह्वाग्रे। वह सारी वेद विद्या इसके जिह्वाग्र पर है। अदंत वेद विद्या इतनी नालकाग्र भागंलो उन्नदी। एनं छात्राः अनुपठन्ति। एनं सर्वनाम पुल्लिंग एतत् शब्दः द्वितीया विभक्तिः एकवचनं छात्राः अकारान्तः पुल्लिंगः छात्रशब्दः प्रथमा विभक्तिः बहुवचनं अनुपठन्ति अनुपूर्वक पठ व्यक्तायां वाचे धातुः लट् लकार प्रथमपुरुषः बहुवचनं। इसको छात्र अनुसरण करते हैं। విద్యార్థులు ఇతనిని అనుకరిస్తున్నారు। తేషాం పఠనం శుకాః శృణ్వంతి అనువదంతి చ। తేషాం
सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनं। पठनम् अकारान्तः नपुंसकलिंग पठन शब्दः द्वितीया विभक्तिः एकवचनं। शुकाः अकारान्तः पुल्लिंगः शुकशब्दः प्रथमा विभक्तिः बहुवचनं। शृण्वन्ति श्रुश्रवणे धातुः लट् लकार प्रथमपुरुषः बहुवचनम्। अनुवदन्ति अनुपूर्वक वदव्यक्तायां वाची धातुः लट् लकार प्रथमपुरुषः बहुवचनम्। उनके पढ़ने को तोते सुनते हैं और पश्चात बोलते हैं। వాళ్ళ చదవడాన్ని చిలుకలు వినుచున్నాయి మరియు తర్వాత అనుచున్నాయి। అనంతరం మునిః కుమారైః సహ క్షేత్రం గచ్చతి తత్ర హలేన భూమిం కృషతి బీజాని చ వపతి। అనంతరం అకారాంతః నపుంసకలింగ అనంతర శబ్దः ప్రథమా విభక్తిः ఏకవచనం। मुनिः इकारान्तः पुल्लिङ्गः मुनिशब्दः प्रथमा विभक्तिः एकवचनं। कुमारैः अकारान्तः पुल्लिङ्गः कुमारशब्दः तृतीया विभक्तिः बहुवचनं। सः अव्ययः क्षेत्रम् अकारान्तः नपुंसकलिङ्गः क्षेत्रशब्दः द्वितीया विभक्तिः एकवचनं। गच्छति गम्लरि गतौ धातुः लट् लकार प्रथमपुरुषः एकवचनं। तत्र अव्ययः हलेन अकारान्तः नपुंसकलिङ्गः हलशब्दः तृतीया विभक्तिः एकवचनं। भूमिम् इकारान्तः स्त्रीलिङ्गः भूमिशब्दः द्वितीया विभक्तिः एकवचनं। कृषति कृशविलेखने धातुः लट् लकार प्रथमपुरुषः एकवचनं। बीजानि अकारान्तः नपुंसकलिङ्ग बीजशब्दः द्वितीया विभक्तिः बहुवचनं। च अव्ययः वपति डुवप बीज संताने छेदने च धातुः लट् लकार प्रथमपुरुषः एकवचनं। हलति भूमिम् इति हलम्। बाद में मुनि कुमारों के साथ खेत जाता है, वहाँ हल से भूमि जोतता है और बीजों को बोता है। తర్వాత ముని కుమారులతో సహా పొలానికి వెళ్ళుచున్నాడు, అక్కడ నాగలితో భూమిని దున్నుతున్నాడు మరియు విత్తనాలను నాటుతున్నాడు। బలివర్ధాః హలం కర్షంతి बलिवर्दाः अकारान्तः पुल्लिङ्गः बलिवर्धशब्दः प्रथमा विभक्तिः बहुवचनं। हलम् अकारान्तः नपुंसकलिङ्गः हलशब्दः द्वितीया विभक्तिः एकवचनं। कर्षन्ति कृशविलेखने धातुः लट् लकार प्रथमपुरुषः बहुवचनं। बैल हल को खींचते हैं, खींच रहे हैं। एड्लू नागलिनी गुंजुतुन्नाई। तान् कुमाराः कशाभिः ताडयन्ति तान् सर्वनाम पुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः बहुवचनं। कुमाराः अकारान्तः पुल्लिङ्गः कुमारशब्दः प्रथमा विभक्तिः बहुवचनं। कशाभिः आकारान्तः स्त्रीलिङ्गः कषाशब्दः तृतीया विभक्तिः बहुवचनं। ताडयन्ति तडि ताडने धातुः लट् लकार प्रथमपुरुषः बहुवचनं। कषति शब्दायते ताडयति वा कषा ताभिः कषाभिः। उनको कुमार कोड़ों से मार रहे हैं। వాట్లను కుమారులు కోరడాలతో కొట్టుచున్నారు। ఏతస్మిన్ ఏవ ఆశ్రమే అయం కుమారः వసతి। ఏతస్మిన్ सर्वनाम पुल्लिंग एतत् शब्दः सप्तमी विभक्तिः एकवचनम्। एव अव्ययः आश्रमे अकारान्तः पुल्लिङ्गः आश्रम शब्दः सप्तमी विभक्तिः एकवचनम्। अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं। कुमारः अकारान्तः पुल्लिङ्गः कुमारशब्दः प्रथमा विभक्तिः एकवचनं। वसति वसनिवासे धातुः लट् लकार प्रथमपुरुषः एकवचनम्। एतस्मिन् विशेषणम् आश्रमे विशेष्यः। अयं विशेषणं कुमारः विशेष्यः। यह कुमार इस आश्रम में रहता है। ఈ కుమారుడు ఈ ఆశ్రమంలో నివసించుచున్నాడు। అయం ముని అస్య పిత। అయం సర్వనామ పుల్లింగ ఇదం శబ్దः ప్రథమా విభక్తిः ఏకవచనం। ముని ఇకారాంతः పుల్లింగः ముని శబ్దः ప్రథమా విభక్తిः ఏకవచనం। అస్య సర్వనామ పుల్లింగ ఇదం శబ్దः షష్ఠీ విభక్తిः ఏకవచనం। పిత ऋकारान्तः पुल्लिङ्गः पितृशब्दः प्रथमा विभक्तिः एकवचनम्। अयं विशेषणं मुनिः विशेष्यः। यह मुनि इसका पिता।
अस्य बालस्य माता भ्राता भगिनी च अत्र एव सर्वे वसन्ति। अस्य सर्वनामपुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं। बालस्य अकारान्तः पुल्लिङ्गः बालशब्दः षष्ठी विभक्तिः एकवचनं। माता ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः प्रथमा विभक्तिः एकवचनं। भ्राता ऋकारान्तः पुल्लिङ्गः भ्रातृशब्दः प्रथमा विभक्तिः एकवचनं। भगिनी ईकारान्तः स्त्रीलिङ्गः भगिनी शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः अत्र अव्ययः एव अव्ययः। सर्वे सर्वनामपुल्लिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं। वसन्ति वसनिवासे धातुः लट्लकार प्रथमपुरुषः बहुवचनम्। अस्य विशेषणं बालस्य विशेष्यः। पाति रक्षति अपत्यं यः स पिता। मान्यते पूज्यते या सा माता। भ्राजते इति भ्राता। भगं यत्नः पित्रादीनां द्रव्यादाने अस्ति अस्याः इति भगिनी। इस बालक के माता पिता माता भाई और बहन यहाँ सब यहीं पर निवास करते हैं। ఈ పిల్లవాన్ని అమ్మ అన్న మరియు అక్క అందరూ ఇక్కడనే నివసించుచున్నారు. ఏతేషాం ఏతత్ గృహం. ఏతేషాం सर्वनाम पुल्लिंग एतत् शब्दः षष्ठी विभक्तिः बहुवचनं. एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं. गृहम् अकारान्तः नपुंसकलिंग गृह शब्दः प्रथमा विभक्तिः एकवचनं. एतत् विशेषणं गृहं विशेष्यः. इदि वील्ल इल्लु. यह इनका घर. इदि वील्ल इल्लु. अहो पावनम् एतत् गृहं भाग्यशाली च कुलम्. अहो अव्ययः पावनम् अकारान्तः नपुंसकलिंग पावन शब्दः प्रथमा विभक्तिः एकवचनं. एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं. गृहम् अकारान्तः नपुंसकलिंग गृह शब्दः प्रथमा विभक्तिः एकवचनं. भाग्यशाली इकारान्तः नपुंसकलिंग भाग्यशाली शब्दः प्रथमा विभक्तिः एकवचनं. च अव्ययः कुलम् अकारान्तः नपुंसकलिंग कुल शब्दः प्रथमा विभक्तिः एकवचनं. पावनम् एतत् विशेषणे गृहं विशेष्यः. भाग्यशाली विशेषणं कुलं विशेष्यः. ओहो यह घर पवित्र और भाग्यशाली कुल. ओहो ఈ ఇల్లు పవిత్రమైనది మరియు భాగ్యశాలి కులము. इति अष्टमः पाठः.